मित्राणि, नमस्कारः। मणिका संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं नवमपाठस्य तृतीयं भागं पठामः। पाठस्य नाम अस्ति विजयतां स्वदेशः इति। मित्राणि, द्वितीये भागे वयं पठितवन्तः यत् महाराणा प्रतापः धनाभावात् स्वदेशं रक्षितुम् असमर्थः, अतः स्वदेशं त्यक्तुं विचिन्तयति। अग्रे किं जातम् इति अधुना पश्यामः। नेपथ्ये विरम्यतां प्रभो विरम्यताम्। नेपथ्ये अर्थात् यवनिकायाः पृष्ठे, पर्दे के पीछे इति हिन्द्याम्। नेपथ्य वह स्थान जहाँ नाटक करने वाले नाटक की तैयारी करते हैं। विरम्यताम् इत्यत्र वि इति उपसर्गः रम् धातुः लोट्लकारः प्रथमपुरुषः एकवचनं वर्तते। स्थीयताम् इत्यर्थः रुकिये इति हिन्द्यर्थः। प्रभो इत्यत्र प्रभु इति उकारान्तपुल्लिङ्गशब्दः सम्बोधने प्रथमाविभक्तिः एकवचनम् अस्ति। हे प्रभु इति हिन्द्यर्थः। पृष्ठतः ध्वनिः श्रूयते यत् हे महाराज, कृपया तिष्ठतु, एतं प्रदेशं त्यक्त्वा न गच्छतु इति भावार्थः। प्रतापः श्रुतपूर्व इव स्वरः सैनिकं प्रति वृक्षम् आरुह्य दृश्यताम् कः एष शब्दापयति। प्रतापः एकं ध्वनिं शृणोति। प्रतापः तं शब्दं कदाचित् पूर्वम् अपि श्रुतवान् आसीत्। सः ध्वनिः प्रतापस्य कृते परिचितः आसीत्। एषः शब्दः कस्य अस्ति इति प्रतापः न स्मरति इति भावार्थः। अधुना शब्दार्थान् पश्यामः। श्रुतपूर्वः इत्यत्र श्रुतपूर्व इति अकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः एकवचनम् अस्ति, अर्थात् यः पूर्वं श्रुतः सः श्रुतपूर्वः। पहले सुना हुआ इति हिन्द्यर्थः। इव इति अव्ययपदं सदृशम् इति हिन्द्यर्थं बोधयति। स्वरः स्वर इति अकारान्तपुल्लिङ्गशब्दः प्रथमाविभक्तिः एकवचनं च वर्तते, इत्युक्ते ध्वनिः। वृक्षम् आरुह्य अर्थात् वृक्षस्य उपरि आरोहणं कृत्वा। आरुह्य इत्यत्र आ उपसर्गः रुः धातुः ल्यप्रत्ययः च अस्ति। चढकर इति हिन्द्यर्थः भवति। दृश्यताम् इत्यत्र दृश् इति धातोः लोट्लकारी प्रथमपुरुषस्य एकवचनम्, इत्युक्ते पश्यतु। शब्दापयति इत्यत्र शब्द इति नामधातुः णिच् प्रत्ययः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। आह्वानं करोति इत्यर्थः। बुलाता है इति हिन्द्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन वाक्यस्य भावम् अवगच्छामः। पूर्वं किं श्रुतम् आसीत्? पूर्वं स्वरः श्रुतः आसीत्। स्वरः कीदृशः आसीत्? स्वरः श्रुतपूर्वः आसीत्। श्रुतपूर्वः इत्यनेन कः अभिप्रायः? यः पूर्वं श्रुतः सः श्रुतपूर्वः भवति। श्रुतपूर्वः स्वरः केन श्रुतः आसीत्? श्रुतपूर्वः स्वरः प्रतापेन श्रुतः आसीत्। प्रतापः सैनिकं
किं कर्तुं वदति? वृक्षम् आरुह्य दृश्यतां कः एष शब्दापयति इति वदति। शब्दापयति इति पदस्य कः अर्थः? शब्दापयति अर्थात् शब्दं करोति। सैनिकः निपुणं निरीक्ष्य, महाराज, मेवाडमन्त्री भामाशाहः खलु एषः? उत्तमतया निरीक्षणं कृत्वा सैनिकः अवदत्, हे महाराज, एषः तु मेवाडप्रदेशस्य मन्त्री भामाशाहः अस्ति इति। निपुणम् इत्यत्र निपुण इति अकारान्तपुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनम् अस्ति। उत्तमम् इत्यर्थः। निरीक्ष्य इत्युक्ते निरीक्षणं कृत्वा अथवा दृष्ट्वा। निरीक्ष्य इत्यत्र निर् उपसर्गः, ईक्ष् धातुः, ल्यप्रत्ययः च अस्ति। महाराज इत्यत्र महाराज इति अकारान्तपुल्लिङ्गशब्दः, सम्बोधने प्रथमा विभक्तिः एकवचनम् अस्ति। हे महाराज इत्यर्थः। मेवाडमन्त्री इत्यत्र मेवाडमन्त्रिन् इति नकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं च वर्तते। मेवाडराज्यस्य मन्त्री इत्यर्थः। भामाशाहः इत्यत्र भामाशाह इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति। भामाशाहः इति मन्त्रिणः नाम। खलु इति निश्चयार्थबोधकम् अव्ययपदम्। एषः इत्यत्र एतद् इति दकारान्तसर्वनामशब्दः, पुल्लिङ्गम्, प्रथमा विभक्तिः एकवचनं च वर्तते। अयम् इत्यर्थः। यः इति हिन्द्यर्थः। इदानीं भावम् अवगच्छामः। निरीक्ष्य अर्थात् निरीक्षणं कृत्वा। निरीक्षणं कः करोति? सैनिकः निरीक्षणं करोति। सैनिकः कथं निरीक्षणं करोति? सैनिकः निपुणं निरीक्षणं करोति। सैनिकः कं पश्यति? सैनिकः भामाशाहं पश्यति। भामाशाहः कः अस्ति? भामाशाहः मेवाडमन्त्री अस्ति। मेवाडमन्त्री इति पदस्य कः अर्थः? मेवाडमन्त्री अर्थात् मेवाडराज्यस्य मन्त्री इत्यर्थः। प्रतापः। अये, भामाशाहः आगतः। कथमस्माकं दौर्भाग्यं, भवतापि परिज्ञातम्। अधुना अस्य वाक्यस्य शब्दार्थान् पश्यामः। अये इति अव्ययपदम् हे इत्यर्थः। आगतः इत्यत्र आङ् इति उपसर्गः, गम् धातुः, क्तप्रत्ययः, अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं च वर्तते। आगतवान् इत्यर्थः। कथम् इति अव्ययपदं केन प्रकारेण इत्यर्थं बोधयति। अस्माकम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः, षष्ठी विभक्तिः बहुवचनम् अस्ति। हमारा इति हिन्द्यर्थः। दौर्भाग्यम् इत्यत्र दौर्भाग्य इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् असमीचीना परिस्थितिः। दुर्भाग्य इति हिन्द्यर्थः। भवता इत्यत्र भवत् इति तकारान्तसर्वनामपुल्लिङ्गशब्दः, तृतीया विभक्तिः एकवचनम् अस्ति। त्वया अर्थात् भामाशाहेन। अपि इति अव्ययपदं भी इति हिन्द्यर्थं बोधयति। परिज्ञातम्
इत्यत्र परि उपसर्गः ज्ञाधातुः क्तप्रत्ययः च अस्ति। ज्ञातम् इत्यर्थः। इदानीं भावम् अवगच्छामः। आगतः अर्थात् आगच्छत् अथवा आगतवान्। कः आगतः? भामाशाहः आगतः। भामाशाहः आगतः इति कः पृच्छति? भामाशाहः आगतः इति प्रतापः पृच्छति। भवता परिज्ञातम् इत्यत्र भवता इति पदं कस्मै प्रयुक्तम्? भवता परिज्ञातम् इत्यत्र भवता इति पदं भामाशाहाय प्रयुक्तम्। भामाशाहेन किं परिज्ञातम्? भामाशाहेन दौर्भाग्यं परिज्ञातम्। भामाशाहेन केषां दौर्भाग्यं परिज्ञातम्? भामाशाहेन अस्माकं दौर्भाग्यं परिज्ञातम्। दौर्भाग्यम् इत्यनेन कः अभिप्रायः? प्रतापस्य सविधे युद्धाय धनस्य वस्तूनां च अभावः अस्ति, अतः सः राज्यं त्यक्त्वा गच्छति इति दौर्भाग्यम् अस्ति। अत्र अस्माकम् इति पदं केषां कृते प्रयुक्तम्? अत्र अस्माकम् इति पदं प्रतापस्य सैनिकानां च कृते प्रयुक्तम्। भामाशाहः धनराशिमादाय आयाति। भामाशाहः सप्रणामम् अन्नदातः सेवकं परित्यज्य कुत्र प्रस्थितो भवान्? यदा भामाशाहः सूचनां प्राप्नोति यत् धनाभावेन ग्रस्तः प्रतापः राज्यं परित्यज्य कुत्रचित् अन्यत्र गच्छति, तदा सः देशरक्षार्थं धनराशिम् आदाय वनम् आयाति इति भावः। अधुना शब्दार्थान् ज्ञास्यामः। आदाय इत्यत्र आ उपसर्गः दा धातुः ल्यप्रत्ययः च वर्तते। स्वीकृत्य इति अस्य अर्थः। आयाति इत्यत्र आ उपसर्गः या धातुः लट्लकारः प्रथमपुरुषः एकवचनं च वर्तते, अर्थात् आगच्छति। धनराशिम् इत्यत्र धनराशि इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति, इत्युक्ते बहुधनम्। सप्रणामम् इत्यत्र सप्रणाम इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं च अस्ति, अर्थात् प्रणामेन सहितम्। अन्नदातः इत्यत्र अन्नदातृशब्दः पुल्लिङ्गं सम्बोधने एकवचनम् अस्ति, अर्थात् हे महाराणा प्रताप अथवा यः अन्नं ददाति सः। सेवकम् इत्यत्र सेवक इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, इत्युक्ते दासम्। परित्यज्य इत्यत्र परि उपसर्गः त्यज् धातुः ल्यप्रत्ययः अस्ति, त्यक्त्वा इत्यर्थः। कुत्र प्रस्थितो भवान्? अर्थात् हे प्रताप, भवान् मां त्यक्त्वा कुत्र गतवान्? प्रस्थितः इत्यत्र प्र उपसर्गः स्था धातुः क्तप्रत्ययः अस्ति। प्रस्थानं कृतवान् इति अस्य अर्थः। भवान् इत्यत्र भवत् इति तकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् महाराणा प्रतापः। अधुना भावावबोधनात्मकं कार्यं पश्यन्तु। आयाति अर्थात् आगच्छति। कः आयाति? भामाशाहः आयाति। भामाशाहः किं करोति?
भामाशाहः आयाति। भामाशाहः किं कृत्वा आयाति? भामाशाहः आदाय अर्थात् स्वीकृत्य आयाति। भामाशाहः किम् आदाय आयाति? भामाशाहः धनराशिं स्वीकृत्य आगच्छति। वाक्ये अन्नदातः इति पदं कस्मै प्रयुक्तम्? वाक्ये अन्नदातः इति पदं प्रतापाय प्रयुक्तम्। प्रतापः कं परित्यज्य प्रस्थितवान्? प्रतापः सेवकं परित्यज्य प्रस्थितवान् अर्थात् अगच्छत्। सेवकः इति पदं कस्मै प्रयुक्तम्? सेवकः इति पदं भामाशाहाय प्रयुक्तम् अस्ति। भामाशाहः कस्य सेवकः अस्ति? भामाशाहः प्रतापस्य सेवकः अस्ति। वाक्ये भवान् इति पदं कस्मै प्रयुक्तम्? वाक्ये भवान् इति पदं प्रतापाय प्रयुक्तम्। सप्रणामम् इत्यनेन पदेन कः भावः? प्रणामं कृत्वा इति भावः। कः प्रणामं करोति? भामाशाहः प्रणामं करोति। भामाशाहः कं प्रणमति? भामाशाहः प्रतापं प्रणमति। भामाशाहः प्रतापं केन शब्देन सम्बोधयति? अन्नदातः इति शब्देन सम्बोधयति। प्रतापः दीर्घं निःश्वस्य न क्वापि बन्धो गन्तुमपि न शक्यते। धनसेनयोः अभावे देशरक्षणाय पर्याकुलाः स्मः। हे भामाशाह, स्वदेशं त्यक्त्वा वयं कुत्र गच्छामः? अस्माकं सविधे धनस्य, सेनायाः च अभावः अस्ति। कथं देशस्य रक्षां कुर्मः इति चिन्ता अस्ति इति भावार्थः। अधुना शब्दार्थान् अवगच्छामः। दीर्घं निःश्वस्य। निःश्वस्य इत्यत्र निस् उपसर्गः, श्वस् धातुः, ल्यप्रत्ययः च वर्तते। अर्थात् दीर्घं श्वासं परित्यज्य। हे बन्धो, अत्र बन्धुशब्दः सम्बोधने एकवचनम् अस्ति। अर्थात् हे भामाशाह, न क्वापि, क्व अपि इति विच्छेदः। अर्थात् न कुत्रापि। गन्तुमपि, गन्तुम् अपि इति पदविभागः। गन्तुम् इत्यत्र गम् धातुः, तुमुन् प्रत्ययः च वर्तते। गमनं कर्तुम् इति अर्थः। अपि इति अव्ययपदं भी इति हिन्द्यर्थं बोधयति। न इति निषेधार्थबोधकम् अव्ययपदं न हि इति हिन्द्यर्थं बोधयति। शक्यते इत्यत्र शक् इति धातुः, लट्लकारः प्रथमपुरुषः, एकवचनम् अस्ति। शक्नोति इत्यर्थः। धनसेनयोः इत्यत्र धनसेना शब्दः षष्ठीविभक्तिः द्विवचनम् अस्ति। अर्थात् धनस्य, सेनायाः च। अभावे इत्यत्र अभाव इति अकारान्तपुल्लिङ्गशब्दः सप्तमीविभक्तिः एकवचनम् अस्ति। इत्युक्ते न्यूनतायाम्। देशरक्षणाय इत्यत्र देशरक्षण इति अकारान्तनपुंसकलिङ्गशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति। देशस्य रक्षार्थम्। पर्याकुलाः इत्यत्र पर्याकुल इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति। इत्युक्ते व्याकुलाः अथवा चिन्तिताः। स्मः इत्यत्र
अस् धातुः लट्लकारः उत्तमपुरुषः बहुवचनम् अस्ति। भवामः इति भावः। इदानीं भावावबोधनात्मकं कार्यं कुर्मः। निश्वस्य अर्थात् दीर्घं श्वासं स्वीकृत्य। कः दीर्घं निश्वसिति? प्रतापः दीर्घं निश्वसिति। दीर्घं निश्वस्य इति वाक्यांशः किं सूचयति? दीर्घं निश्वस्य इति वाक्यांशः दुःखस्य भावं सूचयति। वाक्ये बन्धो इति पदं कस्मै प्रयुक्तम्? वाक्ये बन्धो इति पदं भामाशाहाय प्रयुक्तम्। प्रतापेन किं कर्तुं न शक्यते? प्रतापेन गन्तुं न शक्यते। गन्तुं न शक्यते इत्यनेन कः भावः प्रकटीकृतः? गन्तुं न शक्यते इत्यनेन असामर्थ्यस्य भावः प्रकटीकृतः। प्रतापः किमर्थं पर्याकुलः अस्ति? प्रतापः देशरक्षणाय पर्याकुलः अस्ति। प्रतापस्य सविधे देशरक्षणाय कयोः अभावः अस्ति? प्रतापस्य सविधे देशरक्षणाय धनस्य, सेनायाः च अभावः अस्ति। अत्र स्मः इति क्रियापदस्य प्रयोगः बहुवचने अस्ति। एषः प्रयोगः वयम् इति कर्तृपदं सूचयति। वयम् अर्थात् अहं, मम सैनिकाः च। भामाशाहः भवतः चिन्तातुरतां परिज्ञाय भग्नमिव मे हृदयम्। धनराशिं निर्दिश्य इयं सम्पत्तिः खलु कस्मै प्रयोजनाय? ईदृशे एव कर्मणि अस्याः प्रयोगः श्रेयान्। भामाशाहः प्रतापं वदति यत् भवान् चिन्तितः इति ज्ञात्वा मया दुःखम् अनुभूतम्। यदि अस्य धनस्य प्रयोगः स्वदेशस्य रक्षार्थं भविष्यति तर्हि अस्य धनस्य उत्तमः प्रयोगः भविष्यति इति भावः। अधुना शब्दार्थान् अवगच्छामः। भवतः इत्यत्र भवत् इति तकारान्तसर्वनाम पुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति। अर्थात् प्रतापस्य। चिन्तातुरतां, चिन्ता आतुरताम् इति विच्छेदः। व्याकुलताम् अथवा चिन्ताम् इति अस्य अर्थः। परिज्ञाय इत्यत्र परि उपसर्गः ज्ञाधातुः ल्यप्रत्ययः वर्तते। ज्ञात्वा इत्यर्थः। भग्नमिव, भग्नम् इव इति विच्छेदः। अर्थात् नष्टम् इव। मे इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं षष्ठीविभक्तिः एकवचनं च वर्तते। मम इत्यर्थः। अर्थात् भामाशाहस्य। हृदयम् इत्यत्र हृदय द्वितीया विभक्तिः एकवचनम् अस्ति। हृदयम् अथवा मनः इत्यर्थः। धनराशिं निर्दिश्य अर्थात् धन को दिखाकर इति हिन्द्याम्। निर्दिश्य इत्यत्र निर् उपसर्गः दिश् धातुः ल्यप्रत्ययः च वर्तते। प्रदर्श्य इत्यर्थः। दिखाकर इति हिन्द्याम्। इयम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः स्त्रीलिङ्गं प्रथमाविभक्तिः एकवचनम् अस्ति। एषा इत्यर्थः। सम्पत्तिः इत्यत्र सम्पत्ति इति इकारान्तस्त्रीलिङ्गशब्दः प्रथमाविभक्तिः एकवचनं वर्तते। धनम् इत्यर्थः। खलु इति अव्ययपदं निश्चयार्थबोधकम् अस्ति। कस्मै इत्यत्र
किम् इति मकारान्तसर्वनामशब्दः पुल्लिङ्गं चतुर्थी विभक्तिः एकवचनम् अस्ति। कस्य कृते इत्यर्थः। प्रयोजनाय इत्यत्र प्रयोजन इति अकारान्तपुल्लिङ्गशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति। अर्थात् किमर्थम् अस्ति। ईदृशे इत्यत्र ईदृश इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति। अर्थात् देशस्य सेवासदृशे। कर्मणि इत्यत्र कर्मन् शब्दः नपुंसकलिङ्गं सप्तमी विभक्तिः एकवचनम् अस्ति। कार्ये इत्यर्थः। अस्याः इत्यत्र इदम् इति मकारान्तसर्वनामस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम्। एतस्याः इत्यर्थः। प्रयोगः इत्यत्र प्रयोग इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते। उपयोगः इत्यर्थः। श्रेयान् इत्यत्र श्रेयस् इति सकारान्तशब्दः पुल्लिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। अर्थात् मङ्गलप्रदः। कल्याण को देने वाला इति हिन्द्यर्थः। अधुना भावावबोधनात्मकं कार्यं पश्यामः। भग्नमिव अर्थात् छिन्नम् एव। किं भग्नम् अभवत्? हृदयं भग्नम् अभवत्। कस्य हृदयं भग्नमिव जातम्? भामाशाहस्य हृदयं भग्नमिव जातम्। भामाशाहस्य हृदयं किमर्थं भग्नमिव जातम्? चिन्तातुरतां परिज्ञाय भामाशाहस्य हृदयं भग्नमिव जातम्। वाक्ये मे इति पदं कस्मै प्रयुक्तम्? वाक्ये मे इति पदं भामाशाहाय प्रयुक्तम्। कस्य चिन्तातुरतां परिज्ञाय भामाशाहस्य हृदयं भग्नमिव जातम्? प्रतापस्य चिन्तातुरतां परिज्ञाय भामाशाहस्य हृदयं भग्नमिव जातम्। का चिन्ता आसीत्? धनाभावात् देशस्य रक्षणं कथं भविष्यति इति चिन्ता आसीत्। प्रतापस्य चिन्तां कः ज्ञातवान्? प्रतापस्य चिन्तां भामाशाहः ज्ञातवान्। भामाशाहः किं निर्दिशति? भामाशाहः धनराशिं निर्दिशति। कस्याः प्रयोगः श्रेयान् अर्थात् श्रेष्ठः भवति? सम्पत्तेः प्रयोगः श्रेयान् भवति। सम्पत्तेः प्रयोगः कदा श्रेयान् भवति? यदा सम्पत्तेः प्रयोगः देशसेवायै क्रियते। इयं सम्पत्तिः खलु कस्मै प्रयोजनाय इत्यनेन कः भावः? यदि सम्पत्तेः प्रयोगः देशस्य कृते न क्रियते तर्हि सम्पत्तेः किमपि प्रयोजनं न अस्ति इति भावः। प्रतापः। सत्यं वदति भवान्। भामाशाहस्य वचनानि श्रुत्वा प्रतापः वदति यत् भामाशाहः यत् वदति तत् एव सत्यम् अस्ति। भामाशाह, भवान् सत्यं वदति। देशस्य रक्षार्थं सेवानिमित्तं च यद् धनं प्रयुज्यते तस्य एव धनस्य उत्तमं प्रयोजनं भवति। तद्धनं कल्याणप्रदं भवति इति भावार्थः। सत्यम् इत्यत्र सत्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। समीचीनम् इत्यर्थः। वदति इत्यत्र वद इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। कथयति इत्यर्थः। भवान् इत्युक्ते त्वम् अर्थात् भामाशाहः। आप इति हिन्द्याम्। भामाशाहः। यद्येवं तर्हि गृह्यताम्।
त्रोट्यन्तां पारतन्त्र्यशृङ्खलाः स्वकीयैः लौहबाहुभिः स्वतन्त्रः क्रियतां स्वदेशः धनराशिं प्रतापचरणयोः अर्पयति। धनस्य उत्तमं प्रयोजनं देशस्य रक्षा अस्ति, तर्हि एतद् धनं स्वीकृत्य स्वतन्त्रः क्रियतां स्वदेशः। एवम् उक्त्वा भामाशाहः समग्रं धनराशिं महाराणा प्रतापस्य चरणयोः समीपे अर्पयति इति भावः। अधुना शब्दार्थान् पश्यन्तु। यद्येवं, यदि, एवम् इति विच्छेदः, अर्थात् देशसेवायाः कृते धनस्य दानेन प्रयोजनं भवति तर्हि। गृह्यताम् इत्यत्र गृहधातुः णिच् प्रत्ययः लोट्लकारः प्रथमपुरुषः एकवचनं स्वीकरोतु इत्यर्थः। त्रोट्यन्ताम् इत्यत्र तृट् धातुः णिच् प्रत्ययः लोट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् त्रोटनं कुर्वन्तु। तोड़ दीजिए इति हिन्द्यर्थः। पारतन्त्र्यशृङ्खलाः इत्यत्र पारतन्त्र्यशृङ्खला इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् पराधीनतायाः बन्धनानि। स्वकीयैः इत्यत्र स्वकीया इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति, अर्थात् स्वस्य ये सन्ति तैः। लौहबाहुभिः इत्यत्र लौहबाहु इति उकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति। लौहतुल्याः ये बाहवः सन्ति तैः इत्यर्थः। लौहः अर्थात् अयः अथवा लोहा। बाहुः इत्युक्ते भुजा अथवा बाह इति हिन्द्यर्थः। स्वतन्त्रः क्रियतां स्वदेशः अर्थात् स्वकीयं मेवाडप्रदेशं स्वतन्त्रं करोतु। अर्पयति इत्यत्र ऋधातुः णिच् प्रत्ययः लट्लकारः प्रथमपुरुषः एकवचनं च वर्तते। अर्पणं करोति इति अस्य अर्थः। अधुना अस्य वाक्यस्य भावं जानीमः। भामाशाहः किं स्वीकर्तुं वदति? भामाशाहः धनं स्वीकर्तुं वदति। भामाशाहः काः त्रोटयितुं वदति? भामाशाहः शृङ्खलाः त्रोटयितुं वदति। भामाशाहः कीदृशाः शृङ्खलाः त्रोटयितुं वदति? भामाशाहः पारतन्त्र्यशृङ्खलाः त्रोटयितुं वदति। भामाशाहः कैः पारतन्त्र्यशृङ्खलाः त्रोटयितुं वदति? भामाशाहः लौहबाहुभिः पारतन्त्र्यशृङ्खलाः त्रोटयितुं वदति। पारतन्त्र्यशृङ्खलाः त्रोट्यन्ताम् इति वाक्येन कः भावः? स्वदेशं स्वतन्त्रं क्रियताम् इति भावः। कः धनराशिम् अर्पयति? भामाशाहः धनराशिम् अर्पयति। भामाशाहः धनराशिं कस्य चरणयोः अर्पयति? भामाशाहः धनराशिं प्रतापस्य चरणयोः अर्पयति। कः स्वतन्त्रः करणीयः? स्वदेशः स्वतन्त्रः करणीयः। प्रतापः साश्चर्यं किमिदं भवान् करोति? नाहं दत्तां सम्पत्तिं पुनः आददामि। भामाशाहः स्वकीयं सर्वं धनं मह्यं ददाति इति दृष्ट्वा प्रतापः आश्चर्येण वदति। भामाशाह अहं दत्तं धनं पुनः न स्वीकरोमि इति भावः। अधुना शब्दार्थान् पश्यामः।
साश्चर्यम् अर्थात् आश्चर्येण सहितम्। आश्चर्य के साथ इति हिन्द्यर्थः। किमिदं, किम् इदम् इति विच्छेदः। किम् इति अव्ययपदं क्या इति हिन्द्यर्थं बोधयति। इदम् इत्यत्र इदम् इति मकारान्तसर्वनामशब्दः नपुंसकलिङ्गं प्रथमा विभक्तिः एकवचनम् अस्ति। एतत् इत्यर्थः। भवान् इत्यत्र भवत् इति तकारान्तसर्वनाम पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् भामाशाहः। करोति इत्यत्र कृ इति धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, क्रियते इत्यर्थः। नाहं, न अहम् इति विच्छेदः। न इति निषेधात्मकम् अव्ययपदं न हि इति हिन्द्यर्थं बोधयति। अहम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रतापः। दत्ताम् इत्यत्र दा इति धातुः क्ताप्रत्ययः आकारान्तस्त्रीलिङ्गशब्दस्य द्वितीया विभक्तेः एकवचनम्। दानं कृताम् इत्यर्थः। दी गई इति हिन्द्यर्थः। सम्पत्तिम् इत्यत्र सम्पत्ति इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, धनम् इत्यर्थः। आददामि इत्यत्र आङ् इति उपसर्गः दा धातुः लट्लकारः उत्तमपुरुषः एकवचनं च अस्ति। स्वीकरोमि इत्यर्थः। अधुना वाक्यस्य भावं जानीमः। कः आश्चर्येण वदति? प्रतापः आश्चर्येण वदति। प्रतापः कां न स्वीकरोति? प्रतापः सम्पत्तिं न स्वीकरोति। प्रतापः किमर्थम् आश्चर्ययुक्तः भवति? भामाशाहः सम्पूर्णसम्पत्तिं देशरक्षणार्थं दातुम् इच्छति इति दृष्ट्वा प्रतापः आश्चर्ययुक्तः भवति। प्रतापः कीदृशीं सम्पत्तिं न स्वीकरोति? प्रतापः दत्तां सम्पत्तिं न स्वीकरोति। अस्मिन् वाक्ये भवान् इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये भवान् इति पदं भामाशाहाय प्रयुक्तम्। भामाशाहः किं करोति? भामाशाहः स्वकीयं सर्वं धनं प्रतापाय ददाति। यदा भामाशाहः सर्वं धनं प्रतापाय ददाति तदा प्रतापः किं वदति? तदा प्रतापः वदति यत् नाहं दत्तां सम्पत्तिं पुनः आददामि इति। ततः भामाशाहः वदति, भामाशाहः सविनयं गृह्यतां भगवन् देशं धर्मं च रक्षितुम्। प्रतापस्य वचनं श्रुत्वा भामाशाहः सविनयं वदति यत् देशस्य धर्मस्य च रक्षां कर्तुम् एतद्धनं स्वीकरोतु इति भावार्थः। अधुना शब्दार्थान् अवगच्छामः। सविनयम् अर्थात् विनयेन सहितम् अथवा विनयपूर्वकम्। विनयः इत्युक्ते विनम्रस्वभावः भवति। गृह्यताम् इत्यत्र ग्रहधातुः लोट्लकारः प्रथमपुरुषः एकवचनं च वर्तते। ग्रहणं करोतु अथवा स्वीकरोतु इत्यर्थः। भगवन् इत्यत्र भगवत् इति तकारान्तपुल्लिङ्गशब्दः सम्बोधने प्रथमा विभक्तिः एकवचनं च वर्तते, अर्थात् हे प्रताप। देशम् इत्यत्र देश इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, राष्ट्रम् इत्यर्थः।
धर्मम् इत्यत्र धर्म इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति। धर्मको इति हिन्द्यर्थः। रक्षितुम् इत्यत्र रक्ष धातुः तुमुन् प्रत्ययः अस्ति। रक्षां कर्तुम् इति अस्य अर्थः। मित्राणि, अधुना प्रश्नोत्तरमाध्यमेन भावम् अवगच्छामः। अस्मिन् वाक्ये भगवन् इति पदं कस्मै प्रयुक्तम्? अस्मिन् वाक्ये भगवन् इति पदं प्रतापाय प्रयुक्तम्। भामाशाहः प्रतापाय किं ग्रहीतुं वदति? भामाशाहः प्रतापाय धनं ग्रहीतुं वदति। भामाशाहः किमर्थं प्रतापाय धनं ददाति? भामाशाहः देशं धर्मं च रक्षितुं प्रतापाय धनं ददाति। प्रतापः। धन्योऽसि मन्त्रिवर्या, त्वदीया जननी धन्या, सुकुले जातोऽसि। भामाशाहः देशस्य रक्षार्थं सर्वं धनम् अर्पयति इति दृष्ट्वा प्रतापः तं वदति यत् भवान् महान् अस्ति। भवतः माता अपि धन्या अस्ति। भवान् उत्तमवंशे जन्म प्राप्तवान् इति वाक्यस्य भावार्थः। अधुना शब्दार्थान् पश्यन्तु। धन्योऽसि, धन्यः असि इति विच्छेदः, अर्थात् भवान् महान् अस्ति। धन्यः इत्यत्र धन्य इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् महान्। असि इत्यत्र अस् इति धातुः लट्लकारः मध्यमपुरुषः एकवचनम् अस्ति। हो इति हिन्द्यर्थः। मन्त्रिवर्य इत्यत्र मन्त्रिवर्य इति अकारान्तपुल्लिङ्गशब्दः सम्बोधने प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् भामाशाह। त्वदीया अर्थात् भवतः। जननी इत्यत्र ईकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, माता इत्यर्थः। धन्या इत्यत्र धन्या इति आकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् महती। सुकुले इत्यत्र सुकुला इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् उत्तमे वंशे। जातोऽसि, जातः असि इति विच्छेदः, अर्थात् उत्पन्नः असि अथवा जन्म प्राप्तवान् इति। जातः इत्यत्र जन् इति धातुः क्तप्रत्ययः अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। मित्राणि, अधुना वाक्यस्य भावं जानीमः। भामाशाहः कथम् अस्ति? भामाशाहः धन्यः अस्ति। भामाशाहः कीदृशे कुले जातः? भामाशाहः सुकुले जातः। भामाशाहस्य माता किमर्थं धन्या अस्ति? यतः सा देशभक्तस्य भामाशाहस्य जननी, अतः सा धन्या अस्ति। भामाशाहः किमर्थं धन्यः अस्ति? सः देशस्य रक्षार्थं स्वकीयं सर्वम् अर्पयति, अतः भामाशाहः धन्यः अस्ति। 12 वर्षाणि यावत् 25,000 सैनिकानां पालयित्रीं सम्पत्तिमवलोक्य सैनिकान् प्रति 12 वर्षाणि यावत् अर्थात् 12 वर्षाणि पर्यन्तम् अथवा 12 वर्षाणां कृते 25,000 25,000 25 अर्थात् 25 सहस्रम् इत्युक्ते 1000 इति हिन्द्यर्थः।
पञ्चविंशतिसहस्रम् अर्थात् 25,000। सैनिकानाम् इत्यत्र सैनिक इति अकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः बहुवचनम् अस्ति। पालयित्रीम् इत्यत्र पालयित्री इति ईकारान्तस्त्रीलिङ्गशब्दः द्वितीयाविभक्तिः एकवचनम् अस्ति। पालनकर्त्रीम् इत्यर्थः। सम्पत्तिम् इत्यत्र सम्पत्ति इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीयाविभक्तिः एकवचनं च वर्तते। धनम् इत्यर्थः। सम्पत्ति को इति हिन्द्यर्थः। अवलोक्य इत्यत्र अव उपसर्गः लोक् धातुः ल्यप्रत्ययः च अस्ति। दृष्ट्वा इति अस्य अर्थः भवति। सैनिकान् इत्यत्र सैनिक इति अकारान्तपुल्लिङ्गशब्दस्य द्वितीयाविभक्तेः बहुवचनम् अस्ति। आरक्षकान् इत्यर्थः। प्रति इति अव्ययपदं को इति हिन्द्यर्थं बोधयति। अधुना भावावबोधनात्मकं कार्यं पश्यन्तु। अत्र कः सैनिकान् प्रति वदति? अत्र प्रतापः सैनिकान् प्रति वदति। प्रतापः किं कृत्वा सैनिकान् प्रति वदति? प्रतापः अवलोक्य सैनिकान् प्रति वदति। प्रतापः काम् अवलोक्य सैनिकान् प्रति वदति? प्रतापः सम्पत्तिम् अवलोक्य सैनिकान् प्रति वदति। कीदृशीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति? पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति। केषां पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति? सैनिकानां पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति। कति सैनिकानां पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति? 25,000 पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति। कियत्कालं यावत् 25,000 पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति? 12 वर्षाणि 25,000 पालयित्रीं सम्पत्तिम् अवलोक्य प्रतापः सैनिकान् प्रति वदति। अस्मिन्नेव क्षणे स्वदेशं पारतन्त्र्यात् मोचयितुं योत्स्यामहे। भामाशाहम् अभिलक्ष्य सखे एहि गाढं परिष्वजस्व माम्। सेनायाः पोषणार्थं प्रतापः बहुधनं प्राप्य उत्साहेन वदति यत् युद्धं कृत्वा मेवाडप्रदेशं स्वतन्त्रं करिष्यामः। प्रतापः भामाशाहं प्रेम्णा आलिङ्गयति इति भावार्थः। मित्राणि, अधुना शब्दार्थान् ज्ञास्यामः। अस्मिन्नेव क्षणे अर्थात् अस्मिन्नेव समये। स्वदेशम् इत्यत्र स्वदेश इति अकारान्तपुल्लिङ्गशब्दः द्वितीयाविभक्तिः एकवचनम् अस्ति, अर्थात् मेवाडप्रदेशम्। पारतन्त्र्यात् इत्यत्र पारतन्त्र्य इति पञ्चमीविभक्तिः एकवचनम् अस्ति। पराधीनतायाः इत्यर्थः। गुलामी से इति हिन्द्यर्थः। मोचयितुम् इत्यत्र मुच् धातुः निच् तुमुन्प्रत्ययौ स्तः, अर्थात् मुक्तं कारयितुम् अथवा स्वतन्त्रं कारयितुम्। योत्स्यामहे इत्यत्र युद्ध इति आत्मनेपदी धातुः लृट्लकारः उत्तमपुरुषः बहुवचनं च वर्तते। युद्धं करिष्यामः इति अस्य अर्थः। अभिलक्ष्य अत्र अभि उपसर्गः लक्ष् धातुः ल्यप्रत्ययः च अस्ति, अर्थात् लक्षीकृत्य। सखे इत्यत्र सखी इति इकारान्तपुल्लिङ्गशब्दः
संबोधने एकवचनम् अस्ति, अर्थात् हे मित्र। गाढम् इत्यत्र गाढ इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् दृढम्। मजबूती से इति हिन्द्याम्। परिष्वजस्व इत्यत्र परि उपसर्गः श्वज् धातुः, आत्मनेपदं लोट्लकारः, मध्यमपुरुषः, एकवचनं च वर्तते, अर्थात् आलिङ्गनं करोतु। गले लगाओ इति हिन्द्यर्थः। माम् इत्यत्र अस्मद् इति दकारान्तसर्वनामशब्दः, द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् महाराणा प्रतापम्। अधुना वाक्यस्य भावम् अवगच्छामः। योत्स्यामहे अर्थात् युद्धं करिष्यामः। योत्स्यामहे इति क्रियापदस्य कर्तृपदं किमस्ति? योत्स्यामहे इति क्रियापदस्य कर्तृपदं वयम् इति अस्ति। वयम् इति सर्वनामपदेन कः अभिप्रायः? वयम् इति सर्वनामपदेन अभिप्रायः प्रतापः सैनिकाः च इति। प्रतापः सैनिकाः च किं करिष्यन्ति? प्रतापः सैनिकाः च युद्धं करिष्यन्ति। प्रतापः सैनिकाः च किमर्थं युद्धं करिष्यन्ति? प्रतापः सैनिकाः च मोचयितुं युद्धं करिष्यन्ति। प्रतापः सैनिकाः च कं मोचयितुं युद्धं करिष्यन्ति? प्रतापः सैनिकाः च स्वदेशं मोचयितुं युद्धं करिष्यन्ति। प्रतापः सैनिकाः च स्वदेशं कस्मात् मोचयितुं युद्धं करिष्यन्ति? प्रतापः सैनिकाः च स्वदेशं पारतन्त्र्यात् मोचयितुं युद्धं करिष्यन्ति। कदा प्रतापः सैनिकाः च स्वदेशं पारतन्त्र्यात् मोचयितुं युद्धं करिष्यन्ति? अस्मिन्नेव क्षणे प्रतापः सैनिकाः च स्वदेशं पारतन्त्र्यात् मोचयितुं युद्धं करिष्यन्ति। प्रतापः कम् अभिलक्ष्य वदति? प्रतापः भामाशाहम् अभिलक्ष्य वदति। प्रतापः भामाशाहम् अभिलक्ष्य किं वदति? प्रतापः भामाशाहम् अभिलक्ष्य वदति यत् सखे एहि गाढं परिष्वजस्व माम् इति। भामाशाहः अनुगृहीतोऽस्मि। उभौ सस्नेहं परस्परमालिङ्गतः। स्वयं राजा महाराणा प्रतापः मयि एतावत् प्रेम प्रकटयति इति चिन्तयित्वा भामाशाहः गर्वम् अनुभवति। अनुगृहीतोऽस्मि, अनुगृहीतः अस्मि इति विच्छेदः। अनुगृहीतः इत्यत्र अनु उपसर्गः, ग्रहधातुः, क्तप्रत्ययः, पुल्लिङ्गं, प्रथमा विभक्तिः, एकवचनम् अस्ति। कृतज्ञः अथवा उपकृतः इत्यर्थः। जिस पर कृपा की गई है इति हिन्द्यर्थः। अस्मि इत्यत्र अस् धातुः, लट्लकारः, उत्तमपुरुषः, एकवचनम् अस्ति, अर्थात् अहं धन्यः अस्मि। हूँ इति हिन्द्यर्थः। उभौ इत्यत्र उभशब्दः पुल्लिङ्गं, प्रथमा विभक्तिः द्विवचनम् अस्ति, अर्थात् भामाशाह महाराणा प्रतापौ। सस्नेहं स्नेहेन सह, अर्थात् स्नेहभावेन। परस्परम् इत्यत्र परस्पर इति एक दूसरे को हिन्द्यर्थः। आलिङ्गतः अत्र आ इति उपसर्गः, लिङ् धातुः, लट्लकारः, प्रथमपुरुषः, द्विवचनम् अस्ति, इत्युक्ते आलिङ्गनं कुरुतः। गले लगते हैं इत्यर्थः। उभौ अपि प्रीतिभावेन आलिङ्गनं कुरुतः इत्यर्थः। इदानीम् अस्य वाक्यस्य भावं जानीमः। कः अनुगृहीतः? भामाशाहः
अनुगृहीतः। भामाशाहः केन अनुगृहीतः? भामाशाहः प्रतापेन अनुगृहीतः। कौ परस्परमालिङ्गतः? उभौ अर्थात् प्रतापभामाशाहौ परस्परमालिङ्गतः। उभौ कथं परस्परमालिङ्गतः? उभौ सस्नेहं परस्परमालिङ्गतः। तदा सर्वे सैनिकाः वदन्ति यत् सर्वे सैनिकाः धन्योऽस्ति राणा पुनरस्ति मन्त्री, धन्यः द्वयोर्मेलनमस्ति धन्यम्, धन्या वयं स्मः समयश्च धन्यो, धन्यं पुनर्दर्शनमस्ति पुण्यम् इति। आदौ अस्य पदच्छेदं पश्यन्तु। धन्यः अस्ति राणा, पुनः अस्ति मन्त्री, धन्यः द्वयोः मेलनम् अस्ति धन्यं, धन्याः वयं स्मः समयः च धन्यः, धन्यं पुनः दर्शनम् अस्ति पुण्यम्। अधुना श्लोकस्य अन्वयं कुर्मः। राणा धन्यः अस्ति, पुनः च मन्त्री धन्यः अस्ति, द्वयोः मेलनं धन्यम् अस्ति, वयमपि धन्याः स्मः, एषः समयः च धन्यः अस्ति, पुनः च एतयोः भामाशाह महाराणा प्रतापयोः पुण्यं दर्शनम् अपि धन्यम् अस्ति। मित्राणि, अन्वयानुगुणं शब्दार्थान् पश्यामः। राणा इत्यत्र राणा इति आकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् महाराणा प्रतापः। धन्यः इत्यत्र धन्य इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, सौभाग्यवान् इत्यर्थः। अस्ति इत्यत्र अस् इति धातुः लट्लकारः, प्रथमपुरुषः, एकवचनम् अस्ति, वर्तते इत्यर्थः। पुनः इति अव्ययपदं भूयः इत्यर्थं बोधयति। मन्त्री इत्यत्र मन्त्रिन् इति नकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् भामाशाहः। द्वयोः इत्यत्र द्वि इति इकारान्त नित्यं द्विवचनान्तपुल्लिङ्गशब्दः, षष्ठी विभक्तिः द्विवचनञ्च वर्तते, अर्थात् प्रतापस्य भामाशाहस्य च। मेलनम् इत्यत्र मेलन इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रीतिभावेन आलिङ्गनम्। वयम् इत्यत्र अस्मद्दकारान्तसर्वनामशब्दः, प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् सैनिकाः भिल्लाः च। स्मः इत्यत्र अस् इति धातुः लट्लकारः, उत्तमपुरुषः, बहुवचनम् अस्ति, हे इति हिन्द्यर्थः। समयः इत्यत्र समय इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, कालः इत्यर्थः। पुण्यम् इत्यत्र पुण्य इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, पवित्रम् इत्यर्थः। दर्शनम् इत्यत्र दर्शन इति अकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनम् अस्ति, अवलोकनम् इत्यर्थः। पुण्यकारकं दर्शनम् इति भावः। मित्राणि, अधुना भावम् अवगच्छामः। धन्याः सन्ति। के धन्याः सन्ति? सैनिकाः, भिल्लाः च धन्याः सन्ति। अन्यः कः धन्यः अस्ति? अन्यः राणा धन्यः अस्ति। पुनः कः धन्यः अस्ति? पुनः भामाशाहः धन्यः अस्ति। समयः कीदृशः अस्ति? समयः अपि धन्यः अस्ति। पुण्यञ्च किं वर्तते? दर्शनं पुण्यं वर्तते।
कयोः दर्शनं पुण्यम् अस्ति? भामाशाह प्रतापयोः दर्शनं पुण्यम् अस्ति। श्लोके द्वयोः इति पदस्य भावार्थः कः? द्वयोः इति पदस्य भावार्थः भामाशाह प्रतापयोः इति अस्ति। भामाशाह प्रतापयोः मेलनं कथम् अस्ति? भामाशाह प्रतापयोः मेलनं धन्यम् अस्ति। वयम् इति पदं केषां कृते प्रयुक्तम्? वयम् इति पदं सैनिकानां कृते प्रयुक्तम्। मित्राणि, अधुना श्लोकस्य भावार्थं जानीमः। सैनिकाः वदन्ति यत् महाराणा प्रतापः सौभाग्यशाली अस्ति। भामाशाहः अपि भाग्यवान् अस्ति। तयोः मेलनम् अपि धन्यम् अस्ति। अस्माकम् अपि सौभाग्यम् अस्ति यत् एतयोः महापुरुषयोः पवित्रं दर्शनं कृतम्। यतः अस्मिन् काले द्वयोः देशभक्तयोः मेलनं जायमानम् अस्ति। अतः एषः समयः अपि सौभाग्यवान् अस्ति। सर्वान्ते ते सैनिकाः उच्चैः जयघोषं कुर्वन्ति। विजयतां महाराणा, विजयतां भामाशाहः, विजयतां स्वदेशः। विजयतां महाराणा अर्थात् महाराणा प्रतापस्य जयः भवतु। विजयतां भामाशाहः इत्युक्ते भामाशाहस्य अपि जयः भवतु। विजयतां स्वदेशः अर्थात् अस्माकं मेवाडप्रदेशस्य सर्वदा जयः भवतु। पटाक्षेपः। पटस्य आक्षेपः पटाक्षेपः भवति। पटः इत्यत्र पट इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। वस्त्रम् इत्यर्थः। आक्षेपः अर्थात् पातनम्। गिराना इति हिन्द्याम्। मञ्चस्य उपरि या यवनिका भवति तस्याः आक्षेपः क्रियते। मित्राणि, नवमपाठः अत्र समाप्तः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।